श्रीमहालक्ष्मीहृदयस्तोत्रम्। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ मम अग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रम् आगच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धि संस्थिते लक्ष्मी समागच्छ समाधवे। त्वत्कृपादृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णहिरण्मयी समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रम् उद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोध्रे कृपामयी त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वत्गर्भगतहिमादीना सम्प्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी। सुस्थिरा भव सुप्रीत्या प्रसन्नवरदा भव। सादरे मस्तकं हस्तं मम तव कृपया अर्पय। सर्वराजगृहे लक्ष्मी त्वत्कलामयि तिष्ठतु। यथा वैकुण्ठनगरे यथैव क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। अध्यादि महालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धन्यधान्यसमन्विते। प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरुतां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ मम अग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रम् आगच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धि संस्थिते लक्ष्मी समागच्छ समाधवे। त्वत्कृपादृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णहिरण्मयी समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रम् उद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोध्रे कृपामयी त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वत्गर्भगतहिमादीना सम्प्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी। सुस्थिरा भव सुप्रीत्या प्रसन्नवरदा भव। सादरे मस्तकं हस्तं मम तव कृपया अर्पय। सर्वराजगृहे लक्ष्मी त्वत्कलामयि तिष्ठतु। यथा वैकुण्ठनगरे यथैव क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। अध्यादि महालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धन्यधान्यसमन्विते। प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरुतां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं। सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ मम अग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रम् आगच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे। त्वत्कृपादृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णहिरण्मयी समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रम् उद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोध्रे कृपामयी त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वत्गर्भगतहिमादीना सम्प्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी। सुस्थिरा भव सुप्रीत्या प्रसन्नवरदा भव। सादरे मस्तकं हस्तं मम तव कृपया अर्पय। सर्वराजगृहे लक्ष्मी त्वत्कलामयि तिष्ठतु। यथा वैकुण्ठनगरे यथैव क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। अध्यादि महालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धन्यधान्यसमन्विते प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरुतां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ मम अग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रम् आगच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे। त्वत्कृपादृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णहिरण्मयी। समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रम् उद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोध्रे कृपामयी। त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे। त्वत्गर्भगतहिमादीना सम्प्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी। सुस्थिरा भव सुप्रीत्या प्रसन्नवरदा भव। सादरे मस्तकं हस्तं मम तव कृपया अर्पय। सर्वराजगृहे लक्ष्मी त्वत्कलामयि तिष्ठतु। यथा वैकुण्ठनगरे यथैव क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। अध्यादि महालक्ष्मी विष्णुवामाङ्कसंस्थिते। प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धन्यधान्यसमन्विते। प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरुतां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं। सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ मम अग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रम् आगच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धि संस्थिते लक्ष्मी समागच्छ समाधवे। त्वत्कृपादृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णहिरण्मयी। समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रम् उद्धृत्य पुरुतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोध्रे कृपामयी त्वत्तकुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वत्तगर्भगतहिमादीना सम्प्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी सुस्थिरा भव सुप्रीत्या प्रसन्नवरदा भव। सादरे मस्तकं हस्तं मम तव कृपया अर्पय। सर्वराजगृहे लक्ष्मी त्वत्कलामयि तिष्ठतु। यथा वैकुण्ठनगरे यथैव क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। अध्यादि महालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धन्यधान्यसमन्विते प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरुतां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ मम अग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रम् आगच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे। त्वत्कृपादृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णहिरण्मयी समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रम् उद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोध्रे कृपामयी त्वत्तकुक्षिगतं सर्वस्वं। शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वत्तगर्भगतहेमादीना सम्प्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी सुस्थिरा भव सुप्रीत्या प्रसन्नवरदा भव। सादरे मस्तकं हस्तं मम तव कृपया अर्पय। सर्वराजगृहे लक्ष्मी त्वत्कलामयि तिष्ठतु। यथा वैकुण्ठनगरे यथैव क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। अध्यादि महालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतम्। समागच्छ महालक्ष्मी धन्यधान्यसमन्विते प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरुतां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां। श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ मम अग्रतः। नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोके स्थिते लक्ष्मी त्वं समागच्छ सन्निधिं। वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपे स्थिते लक्ष्मी शीघ्रम् आगच्छ सुव्रते। विष्णुना सहिते देवी जगन्मातः प्रसीद मे। क्षीराब्धिसंस्थिते लक्ष्मी समागच्छ समाधवे। त्वत्कृपादृष्टिसुधया सततं मां विलोकय। रत्नगर्भिस्थिते लक्ष्मी परिपूर्णहिरण्मयी समागच्छ समागच्छ स्थित्वा सुपुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले। प्रसन्ने कमले देवी प्रसन्ना वरदा भव। श्रीधरे श्रीमहाभूते त्वदन्तस्य महानिधिं शीघ्रम् उद्धृत्य पुरतः प्रदर्शय समर्पय। वसुन्धरे श्रीवसुधे वसुदोध्रे कृपामयी त्वत्कुक्षिगतं सर्वस्वं शीघ्रं मे त्वं प्रदर्शय। विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वत्तगर्भगतहेमादीना सम्प्रदर्शय दर्शय। अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी। सुस्थिरा भव सुप्रीत्या प्रसन्नवरदा भव। सादरे मस्तकं हस्तं मम तव कृपया अर्पय। सर्वराजगृहे लक्ष्मी त्वत्कला मयि तिष्ठतु। यथा वैकुण्ठनगरे यथैव क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह। अध्यादि महालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं। समागच्छ महालक्ष्मी धन्यधान्यसमन्विते प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकय। दयासुदृष्टिं कुरुतां मयि श्रीः सुवर्णदृष्टिं कुरु मे गृहे श्रीः।